भवं भवानी सहितं नमामि। नीलाम्बुजक्षामलकोमलाङ्गं सीतासमारोपितवां भागं पाणो महासायकचारुशापं नमामि रामं रघुवंशनाथं। देवी प्रपन्नाति प्रसीद प्रसीद मातर जगदोऽखिलेश। प्रसीद विश्वेश्वर पाहि विश्वं समेश्वरे देवि चराचरस्य। शोभनोजवं मारुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये। हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे। हरे राम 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 सीता राम राम राम। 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 औरावधिकं जलेन स्थलीकरणं पुष्पे देवताभिमन्नास्ताभिमस्त्वाभिमन्त्रं हस्तवत्सापूरकमन्तपुष्पाञ्जलिं ॐ यज्ञेन जगमय जन्तदेवास्तानि धर्माणि प्रथमान्यासन्नाते हनाकं महिमानः सचन्ते पूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसह्य साहिले नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। नानासुगन्धपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर्मया दत्तो ग्रहणो परमेश्वर ग्रहणो परमेश्वरि प्रार्थनापूर्वकं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तो प्रदक्षिणां पदे पदे पापोऽहं पापकर्मा पापात्मा पापसम्मात्राहि मां जगज्जननी रक्ष मां परमेश्वरि। नमो सर्वदार्थाय जगदाधारे हेतवे साष्टाङ्गोऽयं प्रणामस्ते प्रयत्नेन मया कृता नमस्करोमि प्रणमामि। बोलो जगत जननी जगदम्बा मैया की, श्रीमद्देवी भागवत महापुराण की, भद्रकाली माता की, भैरव बाबा की, शिव शंकर भगवान की, श्री रामचंद्र भगवान की, हनुमान जी महाराज की, सदगुरुदेव भगवान की, व्यासदेव भगवान की, आज के आनंद के। ओम नमः पार्वती पतये हर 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 महादेव शंभो।